सर्वेभ्यः रामकृष्ण हरि। किं भवन्तः सर्वे जानन्ति वा अद्य किम् अस्ति? अस्तु, अहं वदामि। अद्य संस्कृतदिनं तथा च रक्षाबन्धनम् अस्ति। संस्कृतदिनं वयं किमर्थं तस्य कार्यक्रमं कुर्मः? तर्हि ये पुरातनकाले ऋषिमुनयः सन्ति तेषाम् अद्य त्यागस्य, तपस्य, समर्पणस्य पूजनीयं तथा च स्मरणीयं दिनम् अस्ति। अद्य तेषां शैक्षणिकवर्षं प्रारभ्यते। ते सर्वे आनन्देन अद्य किमपि नूतनं विषयं पठन्ति, वेदान् पठन्ति। अद्य भारते अद्य दिनं संस्कृतसप्ताहम् इत्युक्ते भारते वयं संस्कृतसप्ताहं कुर्मः, परन्तु पूर्णं विश्वे एतद् दिनं संस्कृतदिनम् इति उच्यते। सर्वेषां कृते संस्कृतदिनस्य हार्दाः शुभाशयाः। रक्षाबन्धनस्य हार्दाः शुभाशयाः। धन्यवादः।